सूर्यः प्रातस्मरणस्तोत्रम् प्रातस्मरामि खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृजोऽथतनुर्यजूंषि सामानियस्य किरणाः प्रभवादिहेतुम् ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामि तरणीं ददवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नतमर्चितम् च वृष्टिप्रमोचनविनिग्रहहेतुभूतम् त्रैलोक्यपालनपरम् त्रिगुणात्मकम् च प्रातर्भजामि सवितारमनन्तशक्तिम् पापौघशत्रुभयरोगहरम् परम् च तम् सर्वलोककलनात्मककालमूर्तिम् गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदम् भानोः प्रातःकाले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परम् सुखमवाप्नुयात्। आदित्यहृदयम् शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्त अशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः रश्मिमते अनुष्टाभ्याम् नमः समुद्यते तर्जनेभ्याम् नमः देवासुरनमस्कृताय मध्यमाभ्याम् नमः विवस्वते अनामिकाभ्याम् नमः भास्कराय कनिष्ठिकाभ्याम् नमः भुवनेश्वराय करतलकरपृष्ठाभ्याम् नमः रश्मिमते हृदयाय नमः समुद्यते शिरसे स्वाहा देवासुरनमस्कृताय शिखायै वषटे विवस्वते कवचाय हुम् भास्कराय नेत्रत्रयाय वौषटे भुवनेश्वराय अस्त्राय फट। ध्यानम् प्रत्यस्य विष्णो रूपम् च सत्यत्तस्य च ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानमीमहि। ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुमुख्यम् सनातनम् येन सर्वानरीन्वत्स समरे विजयिष्यसि आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपेन्नित्यम् अक्षय्यम् परमम् शिवम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोघनदः कालो यमः सोमोऽह्यपाम्पतिः पितरो वसवः साध्या हिरश्विनो मरुतो मनुः
वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गभस्तिमान् सुवर्णस्तपनो भानुः स्वर्णरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् निमिरोन्मथनः शम्भुः तुष्टामार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदि ऋग्यजः सामपारकः घनवृष्टिरपां मित्रो विन्ध्यवीथी प्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानाम् पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युदेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तजामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय ऋचये लोकसाक्षिणे नाशयत्येष वैभूतम् तदेव सृजति प्रभुः आयत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणाम् वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवम् जगत्पतिम् एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वम् वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेज नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यम् प्रेक्ष्य दत्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामम् मुदितमनाः परमम् प्रविश्यमाणः निशिचरपति संशयम् विदित्वा सुरगणमध्यगतो वचस्त्वरे श्रीसूर्यमण्डलाष्टकम् नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने यन्मण्डलम् दीप्तिकरम् विशालम् रत्नप्रभम् त्रिदमनादिरूपम् दारिद्र्यदुःखक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् देवगणैः सुपूजितम् विप्रैस्तुतम् भावनमुक्तिकोविदम् तम् देवदेवम् प्रणमामि सूर्यम् पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् ज्ञानघनम् त्वगम्यम् त्रैलोक्यपूज्यम् त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातु माम् तत्सवितुर्वरेण्यम्
यन्मण्डलम् गूढमधिप्रबोधम् धर्मस्य वृद्धिम् कुरुते जनानाम् यत् सर्वपापक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् व्याधिविनाशदक्षम् यदुर्गजस्सामसु सम्प्रगीतम् प्रकाशितम् येन च भूर्भुवः स्वः पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् सर्वजनेषु पूजितम् ज्योतिश्च कुर्याद्यमर्त्यलोके यत्कालकल्पक्षयकारणम् च पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् विश्वसृजाम् प्रसिद्धम् उत्पत्तिरक्षाप्रलयप्रगल्भम् यस्मिन् जगत्संहरतेऽखिलम् च पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् सर्वगतस्य विष्णोः आत्मा परम् धाम विशुद्धतत्त्वम् सूक्ष्मान्तरैर्योगपथानुगम्यम् पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलम् वेदविदः स्मरन्ति पुनातु माम् तत्सवितुर्वरेण्यम् यन्मण्डलम् वेदविदोपगीतम् यद्योगिनाम् योगपथानुगम्यम् तत्सर्ववेदम् प्रणमामि सूर्यम् पुनातु माम् तत्सवितुर्वरेण्यम् मण्डलाष्टदयम् पुण्यम् यः पठेत् सततम् नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयः।